अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। सोमनाथ स्वाभिमान पर्वणि सम्मेलनार्थं प्रधानमन्त्री नरेन्द्र मोदी अद्य करोति गुजरात यात्रां। तावत् प्रधानमन्त्री अद्य सोमनाथ मन्दिरे जायमाने ओंकार मन्त्रोच्चारणे सम्मेलनेन सममेव ड्रोन प्रदर्शनमपि अवलोकयेत्। पश्चिम बंगाल राज्ये नेता विपक्षः सुवेन्दुः अधिकारी मुख्यमन्त्रिपदासीनायै ममता बैनर्जी इत्येतस्यै प्रेषितवान् मानहानिपरं पत्रम्। उक्तवान् 270 होरावधौ एव स्वीय वक्तव्यपरं साक्ष्यं प्रस्तुयात् ममता, उत वा न्यायालय प्रकरणार्थं स्यात् सज्जिता। जनवरी मासस्य 28 दिनाङ्कतः समारप्स्यते संसदः अर्थसङ्कल्पनासत्रम्। सत्रस्य प्रथमं चरणं फेब्रुवरी मासस्य 13 दिनाङ्के समाप्तं भविष्यति। तत्रैव द्वितीयं चरणं मार्च मासस्य 9 दिनाङ्कतः समारप्स्यते। अनुक्रमं विरोध प्रदर्शन मध्ये ईरान देशे अन्तर्जाल सेवा अथ अन्ताराष्ट्रिय दूरभाष संपर्क सेवा अपि बाधिते। ईरान देशस्य सर्वोच्चः नेता अयातुल्ला अली खामेनेई इत्येषः उक्तवान्, वैदेशिक शक्तीनां समक्षं नैव भविष्यामः पराजिताः। क्रीडावार्तायां मलेशिया ओपन बैडमिंटन इति प्रतियोगितायां पीवी सिन्धुः अद्य उपान्त्यचक्रीयायै क्रीडायै सन्नद्धा। अन्तिमे चतुष्के द्वन्द्वे चीन देशस्य द्वितीयया वरिष्ठता प्राप्तया वांग झी इत्यनया समं भवेत् सामुख्यम्। साम्प्रतं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य अर्थात् शनिवासरे रविवासरे च सोमनाथ स्वाभिमान पर्वणि सम्मिलितः भविष्यति। स्वीय कार्यक्रमस्य विषये सूचयन् प्रधानमन्त्री नरेन्द्र मोदी स्वकीये एक्स इत्येतस्मिन् जनसञ्चारपटले लिखितवान् यत् भगवान् श्री सोमनाथः सृष्टेः प्रत्येकस्मिन् कणे विराजते। तस्य च अखण्डयुता आस्था अनन्तकालेभ्यः निरन्तरं प्रवहति। सोमनाथ स्वाभिमान पर्व अस्माकम् आध्यात्मिकपरम्परायाः शक्तेः च प्रतीकभूतमस्ति, यद्धि देशे श्रद्धया भक्तिभावनया अथ उल्लासेन समं परिपाल्यमानमस्ति। एतस्मिन्नेव क्रमे रात्रौ प्रायः 8 वादने सोमनाथ मन्दिरे ओंकारमन्त्रस्य दिव्यजापे सहभागितायाः सौभाग्यं प्राप्स्यामि। ततः परम् अग्रिमे दिने प्रातः प्रायः पादोन 10 वादने मातुः भारत्याः अनेकवीरेभ्यः सन्ततिभ्यः समर्पितायां शौर्ययात्रायां सम्मेलनस्य अथ मन्दिरे दर्शनपूजनस्य च तत्र कार्यक्रमे उपस्थितः भविष्यामि। ततः परं तत्र सार्वजनिके कार्यक्रमे अपि सहभागितायाः अवसरं प्राप्स्यामि। देशे सोमनाथ स्वाभिमान पर्व आयोज्यमानमस्ति। भारतीय सनातन चेतनायाः आस्थायाः अथ सांस्कृतिक स्वाभिमान प्रतीकभूतं सोमनाथ मन्दिरम् अभिलक्ष्य सहस्रवर्षपूर्वम् अनेकानि आक्रमणानि जातानि। पुनरपि सोमनाथ मन्दिरं साम्प्रतमपि जीवति। ऐतिहासिक आध्यात्मिक दृष्ट्या अतीव महत्वपूर्णं सोमनाथ मन्दिरम् आलक्ष्य जातस्य आक्रमणस्य 1000 वर्षाणि सम्पूरितं गतानि। 1000 वर्षपूर्वं महमूद गजनवीत्याख्यः आक्रमणकारी सोमनाथ मन्दिरम् आलक्ष्य आक्रमणं कृतवान् आसीत्। आक्रमणस्य 1000 वर्षपूर्तिमुपलक्ष्य 3 दिवसीय सोमनाथ स्वाभिमान पर्व सविशेषं परिपाल्यमानमस्ति। एतस्याः ऐतिहासिकघटनायाः 1000 वर्षपूर्तिमुपलक्ष्य सोमनाथनगरी पुनः एकवारम् आस्था, स्वाभिमान, सनातन संस्कृतेः च सन्देशं जगति प्रसारयति। अत्रान्तरे सोमनाथ मन्दिरे 24 होरात्मकः ओंकार जापः अनुष्ठीयमानः अस्ति। सोमनाथ
तावत् एषा आसीत् सोमनाथमन्दिरपरा वार्ता। साम्प्रतम् अग्रे वर्धामहे। राजधान्यां नवदिल्ल्यां गतदिने ऐषमः तृतीयान्ताराष्ट्रिय भारतीय भाषा सम्मेलनं समायोजितं गतम्। इन्दिरागान्धी राष्ट्रिय कलाकेन्द्रे IGNCA इत्यत्र आयोजिते एतस्मिन् सम्मेलने 25तः अपि अधिकदेशानां प्रतिनिधयः अथ देशस्य विभिन्नेभ्यः भागेभ्यः समागताः अनेके भाषाविदः सहभागितां समाचरितवन्तः। जनवरी 9 दिनाङ्कतः 11 दिनाङ्कं यावत् आयोज्यमानस्य एतस्य सम्मेलनस्य उद्घाटनं मुख्यातिथिः उपराष्ट्रपतिः CP राधाकृष्णन् वर्यः कृतवान्। स्वीये सम्बोधने उपराष्ट्रपतिः कथितवान् यत् एतत् सम्मेलनं भारतीयभाषाणां समृद्ध्यर्थं विविधतायै अथ संरक्षणाय एकः महत्त्वपूर्णः मञ्चः अस्ति। भारतीयभाषाः भारतं संयोजयितुं महत्त्वपूर्णां भूमिकां निभालयन्ति। Each language enriches in philosophy, science, mathematics, medicine, poetry, and also governance. This plurality is a source of great strength of our nation. When language thrives, a civilization breathes. When a language fades, an entire universe of thought risks being silenced. This ethos found its modern expression in the Constitution of India that recognizes and celebrates linguistic diversity. IPAC इत्येतस्यां समित्यां प्रवर्तननिदेशालयस्य सहसान्वीक्षणकार्येण पश्चिमबङ्गालराज्यस्य राजनीतिः अस्थिरा जाता। एतस्मिन् प्रकरणे राज्यस्य मुख्यमन्त्रिपदासीना ममता बैनर्जी इत्येषा अथ भारतीयजनतापार्टी इत्येतद्दलं पारस्परिकं विवादं कुरुतः। एतस्मिन् हि क्रमे पश्चिमबङ्गालराज्ये नेतृविपक्षः सुवेन्दुः अधिकारी मुख्यमन्त्रिपदासीनायै ममता बैनर्जी इत्येतस्यै मानहानिपरं पत्रं प्रेषितवान्। असौ उक्तवान् यत् 270 होरावधौ एव ममता बैनर्जी स्वीयवक्तव्यपरं साक्ष्यं प्रस्तुयात् उत न्यायालयप्रकरणार्थं सज्जिता स्यात्। संसदीय कार्यमन्त्री किरेन रिजिजू इत्यसौ संसूचितवान् यत् संसदः अर्थसंकल्पनासत्रं जनवरी मासस्य 28 दिनाङ्कतः समारप्स्यते। तावत् एतस्य सत्रस्य प्रथमं चरणं फेब्रुवरी मासस्य 13 दिनाङ्के अवसितं भविष्यति। तत्रैव संसदीय अर्थसंकल्पनासत्रस्य द्वितीयं चरणं मार्च मासस्य 9 दिनाङ्कतः समारप्स्यते इत्यवधेयम्। रेलमन्त्री अश्विनी वैष्णवः रेलविभागस्य शताधिकेभ्यः अधिकारिभ्यः ऐषमः 70तमम् अतिविशिष्टं रेलसेवापुरस्कारं प्रदत्तवान्। तावत् समारोहं सम्बोधयन् केन्द्रीय रेलमन्त्री अश्विनी वैष्णवः रेलविभागस्य कर्मचारिणां कार्याणि अथ परिश्रमं प्रशंसितवान्। असौ अग्रे कथितवान् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः लक्ष्यानुगुणं रेलक्षेत्रे महनीयं परिवर्तनं जायते इति। केन्द्रीय स्वास्थ्य परिवार कल्याण मंत्री JP नड्डा इत्येषः पश्चिमबङ्गालराज्यस्य कल्याणी स्थितस्य एम्स इत्येतस्य चिकित्सालयस्य भ्रमणं कृत्वा स्वास्थ्यसेवानाम् अथ भविष्यस्य विस्तृतयोजनानां समीक्षां विहितवान्। अत्रान्तरे असौ ट्रॉमा इत्येतस्य आपत्कालिकसेवानाम् अथ अत्याधुनिककर्करोगोपचारसुविधानाम् उद्घाटनं कृतवान्। एतेन सममेव JP नड्डाः न्यूमेटिक ट्यूब सिस्टम इत्येतस्याः प्रणाल्याः अपि तत्र उद्घाटनं कृतवान्। विदेशमन्त्री डॉक्टर S जयशंकरः भारत फ्रांस संसदीय मैत्री समूहेन अथ फ्रांस देशस्य सांसदैः समं समुपवेशनं कृतवान्। अत्रान्तरे पक्षद्वयमध्ये वैश्विकस्थितिविषये उदीयमाने प्रविधिप्रभावादिषु विषयेषु तत्र विचारविमर्शः सञ्जातः। सममेव अत्र उपवेशने भारत फ्रांस देशयोः मध्ये समन्वितं रणनीतिकविचाराधारेण द्विपक्षीयं सहयोगम् इतोपि दृढयितुं चर्चा समाचरिता। डॉक्टर जयशंकरः कथितवान् यत् परिवर्तमाने वैश्विकपरिदृश्ये भारत फ्रांस सहभागिता न केवलं सुदृढा अस्ति प्रत्युत भविष्ये व्यापकभूमिकां निभालयितुमपि शक्नोति। भारतीय विशिष्टाभिज्ञानप्राधिकरणेन आधारसम्बद्धः शुभङ्करः उदयः इति समारब्धः। एतस्य उद्देश्यं सामान्यजनेभ्यः आधारसेवानां सरलीकरणम् इतोपि जनानुकूलप्रतिपादनं च अस्ति।
सममेव एषः शुभङ्करः आधारपत्रेण सम्बद्धेषु विवरणेषु परिवर्तनं प्रमाणीकरणं सत्यापनादिकं च सरलभाषायां प्रापयितुं सहायकः भविष्यति। भारतीय विशिष्टाभिज्ञान प्राधिकरणस्य प्रमुखः नीलकण्ठमिश्रः तिरुवनन्तपुरं स्थले आयोजिते कार्यक्रमे एतं शुभङ्करम् अनावृतवान्। नागरिकोड्डयन मंत्रालय पक्षतः नो ऑब्जेक्शन सर्टिफिकेट इत्येतस्य नाम अनापत्तिप्रमाणपत्रस्य प्राप्तेः अनन्तरं शङ्ख एयर इत्याख्येन विमानपरिचालनपरेण समवायेन स्वीयाः उड्डयनसेवाः आरब्धुं सज्जाः तीव्रीकृताः। एषः हि समवायः एतस्य वर्षस्य प्रथमस्य मासत्रयस्य अवधौ विमानपरिचालनम् आरब्धुं योजनां निर्माति। शङ्ख एयर इत्येतस्य अनुसारेण तदीयानि विमानानि अधुना प्रविधिसमीक्षान्तर्गतानि सन्ति अथ भारते सेवाप्रदानाय सज्जीभूतानि सन्ति। उत्तरप्रदेशस्थः शङ्ख एयर इत्याख्यः समवायः विमानपरं समग्रं सञ्चालनं विधास्यति। समवायस्य एतस्य अध्यक्षः प्रबन्धनिदेशकः च श्रवणकुमार विश्वकर्मा अनतिचिरम् एव नागरिकोड्डयनमन्त्रिणं राममोहन नायडू इत्येतं सम्मिल्य विमानपरिचालनपराणां योजनानां विषये सम्बद्धाः सूचनाः अपि विज्ञापितवान्। ईरान देशे प्रशासकीय विरोधप्रदर्शनानाम् अथ अशान्तेः मध्ये अनुक्रमम् अन्तर्जालसेवा अथ अन्ताराष्ट्रिय दूरभाषसम्पर्कसेवा बाधिते जाते। ईरान देशस्य सर्वोच्चः नेता अयातुल्ला अली खामेनेई इत्येषः उक्तवान् यत् वैदेशिकशक्तीनां समक्षं वयं नैव पराजिताः भविष्यामः। साम्प्रतं क्रीडावार्तायां मलेशिया ओपन बैडमिंटन इति प्रतियोगितायां पीवी सिन्धुः अद्य उपान्त्यचक्रीयायै क्रीडायै सन्नद्धा अस्ति। एतस्याः प्रतियोगितायाः अन्तिमे चतुष्के द्वन्द्वे चीन देशस्य द्वितीयया वरिष्ठताप्राप्तया वांग झीयी इत्यनया समं पीवी सिन्धुः प्रतियोगितां क्रीडेत्। प्रियाः वीक्षकाः, संस्कृतजगता सम्बद्धस्य वार्तावली कार्यक्रमस्य प्रसारणम् अद्य सायं 7:30 भविष्यति। एतस्यैव कार्यक्रमस्य पुनः प्रसारणं श्वः अर्थात् रविवासरे प्रातःकाले 7 भविष्यति। पश्यन्तु कार्यक्रमसम्बद्धं प्रचारचलचित्रं हि एतत्। संस्कृत एक भाषा ही नहीं, कहीं ना कहीं एक विचार परंपरा है, एक दर्शन परंपरा है। स्वामी जी ने कहा, गॉड स्पोक वंस एंड ही स्पोक इन संस्कृत। सदा विवेकानन्दमयं सुविवेकमयं स्वानन्दमयम्। एतेन सहैव वार्ता संस्करणमेतत् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।